नाहं तेषां न ते मम केवलार्धपरां हित्वां त्यक्तधर्मां त्यजाम्यहम् अगृह्णां यत्सते पाणिम् अग्निं पर्यणयं च यत् अनुजानामि तत्सर्वम् अस्मिन् लोके परत्र च भरतात् चेत् प्रतीतः स्यात् राज्यं प्राप्येदमव्ययम् यन्मे सदद्यात् पित्रर्थं मां तद्दत्तमागमत् अतरेणु समुद्वस्तं समुत्थाप्य नराधिपम् न्यवर्तत तथा देवी कौसल्या शोककर्षिता हत्वेव ब्राह्मणं कामात् स्पृष्ट्वाग्निमिव पाणिना अन्वतप्यत धर्मात्मा पुत्रं सञ्चिन्त्य तापसम् निवृत्त्यैव सीदतो रतवत्मसु राज्ञो बभौ रूपं ग्रस्तस्यां सुमतो यथा विललाप च दुःखातः प्रियं पुत्रमनुस्मरन् प्रान्तम् अनुप्राप्तं बुद्ध्वा पुत्रम् अथाब्रवीत् वाहनानां च मुख्यानां वहतां तं ममात्मजम् पदानि प्रतिदृश्यन्ते स महात्मा न दृश्यते यः सुखेषु पदानेषु सेते चन्दनरूषितः विद्यमानो महार्हाभिः श्रीभिर्मम सुतोत्तमः स नूनं क्वचिदेवाद्य वृक्षमूलमुपाश्रितः काष्ठं वा यदि वास्मानम् उपधाय स इष्यते उत्तास्यति च मेदिन्याः कृपणः पांसु कुण्ठितः विनिश्वसन् प्रस्रवणात् करेणूनामि वर्षभः द्रक्ष्यन्ति नूनं